ॐ आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। तेजसामसि तेजस्वी त्रयीमूर्ति दिवाकरः पद्मबन्धुः सह प्रांशुः आदित्यः शरणं मम। ग्रहणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूता पीडां हरतु मे रविः। रविस्तोत्रं जपाकुसुमसंकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। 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 रविस्तोत्रं
जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं
प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिम् तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं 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 तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम्
काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं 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 काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्
रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं
तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्
रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रम् जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं
तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् रविस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्